एवं प्राप्ते ब्रूमः खण्डनम् आरभ्यते। नाभाव उपलब्धेः इति सूत्रं। न अभावः, अभावो न बाह्यार्थस्य अपलापकृतः बौद्धेन तन्न युज्यते, अभावो न वक्तव्यः। कुतः? उपलब्धेः तावदेव, उपलभ्यमानत्वात्, ज्ञानाद् व्यतिरिक्तत्वेन अर्थस्य उपलभ्यमानत्वात् तावदेव। तदेव विस्तरेण विवरीयते। न खलु अभावो बाह्यस्यार्थस्य अध्यवसातुं शक्यते। कस्मात्? उपलब्धेः। उपलभ्यते हि प्रतिप्रत्ययं बाह्योर्थः स्तम्भः कुड्यं घटः पटः इति उपलभ्यते। न च उपलभ्यमानस्यैव अभावो भवितुमर्हति। उपलभ्यमानस्य सर्वथा अभावः उच्यते चेत् तत्र स्वानुभव तिरस्कारः स्यात्। यथा हि कश्चित् भुञ्जानः भुजिसाध्यायां तृप्तौ स्वयम् अनुभूयमानायाम् एवं ब्रुवन् नाहं भुञ्जे न वा तृप्यामि इति तद्वत् इन्द्रियसन्निकर्षेण स्वयम् उपलभ्यमानस्य उपलभमान एव बाह्यमर्थं स्वयम् उपलभमानः पुरुषः नाहमुपलभे न च सोऽस्ति इति ब्रुवन् कथम् उपादेयवचनः स्यात्? उपादेयवचनः इत्युक्ते प्रेक्षावान्, नाम उपादेयं वचनं यस्य स्वीकर्तव्यवचनः सः, तेन उच्यमानं कथम् अस्माभिः अन्यदपि किञ्चित् तेन शास्त्रम् उपदिश्यते चेत् कथं विश्वसितुं शक्यते? यत् उपलभ्यते तन्नास्ति इति यदि ब्रूयात्। यतः तस्मात् उपलब्ध्यनुसारेण भवता व्यवस्था क्रियते चेत् एतत्तु न सङ्गच्छते। उपलब्धिस्तु अन्यादृशी एव अस्ति, ज्ञानात् बहिरेव अर्थस्य उपलब्धिरस्ति। ननु नाहमेवं ब्रवीमि न कञ्चित् अर्थमुपलभे इति बौद्धो वदति। अहं कमपि अर्थं नोपलभे इति न ब्रवीमि, किन्तु उपलब्धिव्यतिरिक्तं नोपलभे इति ब्रवीमि। उपलब्धिव्यतिरिक्तं अर्थं नोपलभे, उपलब्धिमेव तदाकारेण अर्थाकारेण उपलभे इति खलु ब्रवीमि। बाढम् एवं ब्रवीषि निरङ्कुशत्वात् ते तुण्डस्य, न तु युक्तिपेतं ब्रवीषि। सत्यम् इत्युक्ते त्वं तथैव ब्रवीषि निरङ्कुशत्वात् ते तुण्डस्य। तुण्डस्य इत्युक्ते जिह्वायाः इत्यर्थः। जिह्वायाः अनियन्त्रितत्वात्, निरङ्कुशत्वात्। जिह्वायाः नियन्त्रणं नास्ति, तस्मात् वदसि त्वं तथैव वदसि, तावता तद् युक्तियुक्तं भवति वा इति। बाढं सत्यम् एवं ब्रवीषि निरङ्कुशत्वात् ते तुण्डस्य, न तु युक्तिपेतं ब्रवीषि। यतः उपलब्धिव्यतिरिक्तोपि बलाद् अर्थस्य अभ्युपगन्तव्य एव। उपलब्धिव्यतिरेकोपि बलाद् अर्थस्य अभ्युपगन्तव्य एव उपलब्धेरेव इति। यदि उपलब्धिं प्रमाणीकृत्य भाषसे, उपलब्धिं परीक्ष्य यदि भाषसे, तर्हि त्वया कथं भाषणीयम्? उपलब्ध्यनुसारेण भाषणीयं, न तु श्रुतिम् आलोच्य भाषसे। उपलब्धिं युक्तिं च अनुसृत्य भाषसे, तर्हि उपलब्ध्यनुसारेण भाषणीयम्। उपलब्धिः कथमस्ति इत्युक्ते अर्थाः वर्तन्ते इति उपलब्धिः। सः किमुक्तवान्? बाह्यार्थान् वयम् अङ्गीकुर्मः, परन्तु उपलब्धिव्यतिरिक्तत्वेन न अङ्गीकुर्मः इति। तस्मात् मम उपलब्ध्यनुसारित्वं ममाप्यस्ति इति एतावता सम्यक् न जातं। यतोहि इदानीमपि उपलब्धिविरुद्धमेव उक्तं। यतोहि बाह्यार्थानां सद्भावमात्रं न अस्माभिरवगम्यते, किन्तु ज्ञानव्यतिरिक्तत्वेन सद्भावः अवगम्यते। तदस्तु, तद् शास्त्रपरीक्षा पश्चात् चिन्तनीया। प्रथमतः उपलब्धिं प्रमाणीकृत्य यदि उच्यते तर्हि तद् इत्थं खण्ड्यते। उपलब्धिविरुद्धं मया नोच्यते इति न वक्तव्यम्। उपलब्धिविरुद्धमेव इदं। यतः अर्थस्य केवलम् उपलब्धिमात्रं न, ज्ञानात् व्यतिरिक्तत्वेन उपलब्धिरस्ति, ज्ञानविषयत्वेन उपलब्धिरस्ति। सा अवश्यम् आलोचनीया एव इति।
यतः उपलब्धिव्यतिरेकोऽपि बलात् अर्थस्य अभ्युपगन्तव्यः खलु अर्थस्य उपलब्धिव्यतिरेकोऽपि बलात् अभ्युपगन्तव्यः अवश्यं बलात् इत्युक्ते अवश्यम् अभ्युपगन्तव्यः कुतः उपलब्धेरेव न हि कश्चित् उपलब्धिमेव स्तम्भः कुड्यं चेत्युपलभते ज्ञानमेव विषयः इति उपलभते वा न ज्ञाननिरूपितः कश्चन अन्यः पदार्थः ज्ञाननिरूपितविषयताश्रयः कश्चन पदार्थः अन्यः उपलभ्यते न हि कश्चित् उपलब्धिमेव स्तम्भः कुड्यं चेत्युपलभते उपलब्धिविषयत्वेनैव तु स्तम्भकुड्यादीन् सर्वे लौकिकाः उपलभन्ते अतश्च एवमेव सर्वे लौकिकाः उपलभन्ते यत् प्रत्याचक्षाण अपि बाह्यार्थमेव व्याचक्षते इत्युक्ते सर्वे लौकिकाः एवमेव उपलभन्ते इति कृत्वा तस्य प्रत्याख्यानं प्रत्याचक्षाणाः भवन्तः यत् प्रत्याचक्षाणाः अपि तस्य निराकरणं कुर्वन्तः भवन्तोपि तथैव उपलभन्ते न केवलम् अन्ये लौकिकाः यत् प्रत्याचक्षाणाः अपि बाह्यार्थमेव व्याचक्षते बाह्यार्थं बाह्यत्वेनैव भवन्तोपि उपलभन्ते तत्र किं प्रमाणं बौद्धोपि एतद् बाह्यार्थं प्रत्याचक्षाणः बौद्धोपि ज्ञानात् बहिरेव विषयम् उपलभते इति वक्तव्यं तत् कथं ज्ञायते इत्युक्ते यद् अन्तर्ज्ञेयरूपं तद् बहिर्वदवभासते इति बौद्धस्य भाषया अवगम्यते त्वदीयभाषया एव मया अवगतं तवापि एवमेव अनुभवः इति कथम् इत्युक्ते त्वं वदसि अन्तः ज्ञेयरूपं तत् बहिर्वदवभासते अन्तः वस्तुगत्या ज्ञानरूपेण विद्यमानं घटपटादिकं बहिर्वदवभासते अन्तः ज्ञेयरूपं तदेव ज्ञेयं घटपटादिकम् अन्तः नाम ज्ञानरूपं वस्तुतः ज्ञानरूपमपि ज्ञेयवत् बहिर्वदवभासते इति वदति भवान् अन्तर्ज्ञेयरूपं तद् बहिर्वदवभासते इति तेपि सर्वलोकप्रसिद्धां बहिरवभासनां संविदं अवभासमानां संविदं प्रतिलभमानाः प्रत्याख्यातुकामाश्च बाह्यमर्थं बहिर्वदिति वत्कारं कुर्वन्ति वत्कारं बहिर्वत् इति यदि बहिर्नास्त्येव तर्हि बहिर्वत् इति किमर्थम् उक्तं सर्वथा नास्ति चेत् ज्ञानमेव उपलभ्यते इति खलु वक्तव्यं ज्ञानमेव उपलभ्यते बहिर्वत् उपलभ्यते इति किमर्थम् अतः बहिर्वत् इत्युक्ते बहिरुपलभ्यते अत एव वत्कारं कुर्वन्ति तेन ज्ञायते भवतः अपि अनुभवस्तथैव इति अस्त्येव अत एव खलु बहिर्वत् इत्युक्तम् अन्यथा ज्ञानमेव मया उपलभ्यते इति खलु वक्तव्यं मया ज्ञानमेव उपलभ्यते किमपि अन्यं नास्ति ज्ञानमेव विषयाकारेण यदा उपलभ्यते तदा बहिर्वत् इति कुर्वन्ति खलु एवं भाषन्ते तदेव तेपि सर्वलोकप्रसिद्धां बहिरवभासमानां संविदं प्रतिलभमानाः प्रत्याख्यातुकामाश्च इत्युक्ते प्रथमतः अर्थप्रतीतिस्तु तवापि एवमेव अनन्तरं प्रत्याख्यातुकामत्वात् प्रत्याख्यानं कर्तुम् इच्छति प्रत्याख्यातुकामाश्च बाह्यमर्थं बहिर्वत् इति वत्कारं कुर्वन्ति इतरथा हि कस्मात् बहिर्वदिति ब्रूयुः न हि विष्णुमित्रः वन्ध्यापुत्रवदवभासते इति कश्चित् आचक्षीत विष्णुमित्रः वन्ध्यापुत्रवत् अवभासते इति कोऽपि न वदति कुतः वन्ध्यापुत्रस्यैव सर्वथा अभावात् वन्ध्यापुत्रस्य अवभासः कुत्रचित् अस्ति वा अस्ति चेत् तद्वत् इति वक्तुं शक्यते अत्र बहिर्वत् इति कथनेन कोऽर्थः बहिरवभासः इति किञ्चित् अस्ति बहिरवभासः इति किञ्चित् अस्ति अत एव बहिर्वत् इत्युक्तं वन्ध्यापुत्रस्य अवभासः क्वापि नास्ति अत एव वन्ध्यापुत्रवदवभासते इति प्रयोगोऽपि नास्ति इति न हि विष्णुमित्रः वन्ध्यापुत्रवदवभासते इति कश्चिदाचक्षीत तस्मात् यथानुभवं तत्त्वम् अभ्युपगच्छद्भिः बहिरेव अवभासते इति युक्तम् अवगन्तुं न तु बहिर्वदवभासते इति तर्हि किं कर्तव्यं स्वानुभवं सर्वानुभवं च परीक्ष्य स्वानुभवं सर्वानुभवं च परीक्ष्य यदा वक्तव्यं
तर्हि बहिर्वत् इत्यपि न वक्तव्यं, बहिरवभासते इति सम्यगेव उच्यतां, बहिरवभासते इत्येव उच्यताम्। अद्वैतिनां ग्रन्थे कुत्रचित् बहिर्वत् अवभासते इति नोच्यते। बहिरेव अवभासस्तु बहिरेव बाह्ये चैतन्ये अध्यस्तम् इति व्यवस्थां कुर्मः खलु। घटस्तु स्वावच्छिन्नचैतन्ये अध्यस्तः, स्वावच्छिन्नचैतन्येन प्रमातृचैतन्यस्य ऐक्ये सति स्वावच्छिन्नचैतन्येन अवभास्यमानं प्रमातृचैतन्येनापि अवभास्यते इति खलु व्यवस्थां कुर्मः। न तु तत्र बहिर्नास्ति इति नोच्यते। कल्पितमिति भवतु, कल्पितमपि कुत्र कल्पितं, यत्र बहिः कल्पितं तदवगन्तव्यं। तदपि श्रुतिं प्रमाणीकृत्य उच्यते। अयं तु न श्रुतिशरणः किन्तु अनुभवयुक्त्यादि शरणः वर्तते। तर्हि तेन तदीययुक्तिरपि अनुभवानुसारिणी, अनुभवम् अनुसृत्य खलु प्रवर्तमाना युक्तिः। तर्हि सा अनुभवं तिरस्कृत्य सा न प्रवर्तयितुं शक्या। अतः अनुभवम् एव आदाय प्रथमतः खण्डनं क्रियते। एतदुपरि सः पृच्छति, ननु बाह्यस्यार्थस्य असम्भवात् बहिर्वदवभासते इत्यध्यवसितं नायं साधुरध्यवसायो यतः प्रमाणप्रवृत्त्यप्रवृत्तिपूर्वकौ संभवासंभवौ अवधार्येते न पुनः संभवासंभवपूर्वके प्रमाणप्रवृत्ति अप्रवृत्ति। सः किं पृच्छति, ननु बाह्यार्थस्य असंभवात् बहिर्वदवभासते इत्यध्यवसितम् इति। बाह्यार्थस्य बाह्यत्वेन अनुभवो नास्ति इति ममापि अभिप्रायो न। बौद्धो वदति, मया किमर्थं बहिर्वदवभासते इत्युच्यते इति चेत् भवता अवगन्तव्यं, केवलम् अनुभवं प्रमाणीकृत्य मया इदं नोच्यते, किन्तु युक्त्या। बाह्यार्थः यदा उपलभ्यते तदा बाह्यार्थः इत्येव उपलभ्यते। भवतां यथा उपलम्भः तथा ममापि तथैव। परन्तु युक्त्या परीक्ष्यमाणे तथा नास्ति इति कृत्वा सर्वम् आन्तरं ज्ञानात्मकम् इति मया निश्चितं। तस्मात् परीक्षैव इदं वक्तव्यं। केवलम् अनुभवमात्रेण इदं न वक्तुं शक्यते। अनुभवस्तु अन्यादृशो भवतु। यथा भवन्मतेपि घटसत्त्वेन अनुभूयते, घटसत्त्वेन अनुभूयते, घटे सत्त्वमस्ति इत्येव निश्चेतव्यम् अनुभवानुसारेण। परन्तु परीक्ष्यमाणे एकेन अधिष्ठानगतसत्त्वेन सर्वत्र सत्प्रतीत्युपपत्तौ घटादीनां स्वरूपसत्त्वं पृथक् न कल्प्यते इति वदता भवता कथं वक्तव्यं? घटस्तु सत्त्वेन सदिव अवभासते। अस्य कोऽर्थः? सदित्येव खलु अवभासते। सदिव इति किमर्थम् इत्युक्ते वस्तुतस्तत्र स्वरूपसत्त्वं नास्ति, अधिष्ठानगतमेव सत्त्वम् इति किल इयं भाषा भवता आश्रिता। तद्वदेव ममापि इति वक्तव्यं खलु। तदेव ननु बाह्यस्य अर्थस्य असम्भवात् बाह्यस्य अर्थस्य वस्तुतः असम्भवात्, बाह्यत्वेन असम्भवात्। परन्तु प्रतीतिस्तु बाह्यत्वेनैव अङ्गीकुर्मः, प्रतीतिस्तु बाह्यत्वेनैव। तथापि विचार्यमाणे पूर्वोक्तरीत्या निरूपयितुमशक्यत्वात्, सन्तानिनः सन्तानस्य भिन्नत्वेन वा अभिन्नत्वेन वा दुर्निरूपत्वात् बहिर्वदवभासते। अविद्यमानत्वाभिप्रायेण वस्तुतः बहिर्न वर्तते। प्रतीतिस्तु भ्रमः, बहिष्त्वांशे भ्रमः ज्ञातव्यं। बौद्धमते बाह्यस्य प्रपञ्चस्य मिथ्यात्वम् इति न वक्तव्यं। मिथ्यात्वं नास्त्येव, तथा न भ्रमितव्यं। बौद्धमतेपि अस्माकमिव मिथ्या बाह्यप्रपञ्चः इति न, इदं न मिथ्यात्वं। किं तर्हि मिथ्या इत्युक्ते बहिष्त्वं मिथ्या। बाह्यस्तु अर्थः ज्ञानस्वरूपेण सत्यः इति तस्य मतं वर्तते। मिथ्यात्ववादो नास्ति। केनचित् रूपेण सत्यत्वे उक्ते मिथ्यात्ववादो नास्ति। अस्माभिस्तु स्वरूपेणैव मिथ्यात्वम् उच्यते। अत एव मया भवता उक्तं खलु ब्रह्मात्मना सत्यम् इति वक्तुं न वक्तव्यम् इत्येव अर्थः। सा तु भाषा कदाचित् श्रूयेत, परन्तु कारणात्मना सत्यम् इत्यस्य सत्यम् इत्यर्थो न।
अतः तथा क्वचित् ग्रन्थे लिख्यते चेदपि तथा तस्य अर्थो न। तस्मात् स्वरूपेणैव मिथ्यात्वं स्वीक्रियते। स्वरूपेण इत्यस्य अर्थः कः? चैतन्यव्यतिरिक्तत्वेन यद्रूपं भासते तत् सर्वात्मना मिथ्या इति। घटः यदा भासते सन् सत्तादात्म्येन भासते, चित्तादात्म्येन भासते। इत्युक्ते चित्तादात्म्यम् अस्ति इति कृत्वैव भासते, सत्तादात्म्यम् अस्ति इति कृत्वैव सदिति भासते। चित्तादात्म्यम् अस्ति इति कृत्वा भासते, सत्तादात्म्यम् अस्ति इति कृत्वा सदिति भासते। कदाचित् इष्टत्वेन भासते, तदा आनन्दांशेऽपि अध्यासो वर्तते इति स्वीकुर्मः। आरोपानुसारेण निमित्तकल्पनम् इति क्रियते। एवञ्च किमर्थमुक्तं? सत्यं। तर्हि घटे प्रतीयमानं सत्त्वं चित्त्वम् अनुकूलत्वम् इष्टत्वम् एतत् सर्वं न घटस्य स्वगतं, तद् न स्वरूपं, तत् पररूपम्, अधिष्ठानस्य स्वरूपम्। अधिष्ठानरूपं तत्र आरोप्य भासमानं। यथा इदं त्वं रजते रजते भासते, न तु तत् रजतगतं, किन्तु अन्यथा ख्यातिमर्यादया भासते इत्येव। एवं खलु? तर्हि तद्गतं किमस्ति? नामरूपं, नामरूपञ्च द्वयमेव। घटगतेन रूपेण घटस्य च रूपस्य सर्वथा तिरस्कार एव। तदेव स्वरूपेण इत्युक्ते स्वकीयं यत् वर्तते तत्सर्वं तिरस्क्रियते खलु। अतः स्वरूपेण मिथ्यात्वं। स्वरूपेण मिथ्यात्वं नाम सच्चिदानन्दात्मकत्वं न तस्य स्वरूपं। सत्त्वं वा चित्तं वा तस्य स्वरूपं न। स्वरूपम् इति यत् वक्तव्यं तत् सर्वथा निषिध्यते इति स्वरूपेण निषेधः इत्यर्थः। निषेधञ्च कृत्वा तस्य अपेक्षितरूपेण अभिषेकोऽपि क्रियते। निषेधञ्च कृत्वा तथैव न विरम्यते अस्माभिः, प्रत्यक्षादियोग्यं तु अङ्गीक्रियते। एवम् अस्माकं व्यवस्था वर्तते। तद् बाह्यत्वेन अनुभूयते वा? बाह्यत्वेनैव। दृष्टिसृष्टिवादेपि यद् अनादित्वेन अनुभूयते तद् अनादित्वेन कल्प्यते इत्युक्तं। सिद्धान्तलेशसङ्ग्रहं पश्यन्तु। यत्किञ्चित् अनादित्वेन अनुभूयते वा? अनादित्वेन कल्प्यते। इन्द्रियसन्निकृष्टज्ञानविषयत्वेन अनुभूयते वा? इन्द्रियसन्निकृष्टजन्यज्ञानविषयत्वेनैव तत् कल्प्यते। यथानुभवं कल्प्यते। बहु न वक्तव्यमस्ति, सर्वत्र योजयतु। यत्किमपि प्रतीयते यथानुभवं व्यवस्थां कृत्वा एव, न अनुभवापलापः क्रियते। अनेन तु किं क्रियते इत्युक्ते अनेनापि क्रियते बहिष्टुम् अध्यस्यते इति। बहिष्टुं कुत्र? ज्ञाने। अवगन्तव्यं। बौद्धप्रक्रियायां विज्ञानवादे किं ख्यातिवादः उच्यते खलु। आत्मख्यातिः इति उच्यते। आत्मख्यातिर्नाम कोऽर्थः? ज्ञानं। ज्ञानमेव रजतं। बहिः प्रतीयमानं रजतं ज्ञानमेव इत्युक्ते कोऽर्थः? रजतं मिथ्या इत्यर्थो न। रजतस्य स्वरूपेण निषेधः तेन न क्रियते। बहिष्टुं मिथ्या। बहिष्टुं कुत्र आरोपितं? ज्ञाने। ज्ञानात्मके रजते। तर्हि ज्ञानात्मकं रजतमस्ति, सत्यमस्ति इति अङ्गीकृतं। ज्ञानस्य या सत्ता तत् सत्ताकमेव अङ्गीकृतं। समसत्ताकं रजतं। सत्ता इति व्यवहारः तेषामपि अस्ति। अतः तत् तुल्ययोगक्षेमं ज्ञानम् इति यत् क्षणिकविज्ञानं वर्तते तत् तुल्ययोगक्षेमं रजतम् अङ्गीकृत्य तस्मिन् तत् कथम् अनुभवव्यवस्थापनाय अनुभवस्य व्यवस्थां सः करोति। कथं करोति इत्युक्ते ज्ञानात्मके रजते बहिष्टुं कल्प्यते इति वदति। बहिष्टांशो मिथ्या। बहिष्टांशः तिरस्क्रियते, न तु रजतं मिथ्या। तुल्यन्यायेन प्रपञ्चस्यापि न मिथ्यात्वं, नायं मिथ्यात्ववादः। बहिर्वदवभासते। वत्कारेण प्रतिषिध्यमानः यः बाध्यमानः अंशः सः खलु मिथ्या भवति। तत् किं? बहिष्टुं। बहिष्टुम् अनिर्वचनीयम् उत्पन्नम् इति नास्ति, तत्र तथा प्रक्रिया नास्ति।
तद् किम् असदेव असदेव अवभासते इति अविद्यया असदेव अवभासते इति स्वीकृतम् असदपि अवभासते अविद्यया अवभासते तथा स्वीकृतं बहिष्टस्य अन्यथा ख्यातिः न एवम् अन्यथा भवता प्रष्टव्यं बहिष्टं कुत्र अस्ति इति बहिष्टं कुत्र अस्ति अतः अन्यथा ख्यातिर्न अन्यथा ख्यातिश्चेदेव खलु कुत्र अस्ति इति प्रष्टव्यम् अन्यत्र एवञ्च अन्यत्र विद्यमानं बहिष्टं अवभासते इति न वक्तुं शक्यते बहिष्टं क्वापि नास्ति वस्तुगत्या तस्मात् असदेव बहिष्टम् अविद्यया भासते इति स्वीकृत्य ख्यातिवादः प्रवर्तितः एवं माध्वमतेपि तथैव असदेव रचितम् अविद्यया भासते इति अविद्यया नाम किं दोषेण अविद्यया इति न वदन्ति दोषेण इति एतेपि तथैव अविद्या नाम दोषविधया अविद्यायाः कारणत्वम् अनादि अविद्या वासना इति किमपि शब्दः प्रयुज्यतां तस्य दोषविधया कारणत्वं दोषेण असदपि भासते इति स्वीकृत्य गतम् अस्तु ननु बाह्यस्यार्थस्य असम्भवात् बहिर्वदवभासते इत्यध्यवसितम् इति तेन उच्यते तदा अस्माभिः खण्ड्यते नायं साधुरध्यवसायः अयं तव निर्णयः समीचीनो न यतः प्रमाणप्रवृत्ति अप्रवृत्तिपूर्वकौ सम्भवासम्भवौ अवधार्येते वस्तु वर्तते न वा इति कथं भवता निर्णीयते प्रथमतः प्रमाणं प्रवर्तते वा तर्हि वर्तते किमपि प्रमाणं न प्रवर्तते वा तर्हि न वर्तते एवं खलु शास्त्रकाराः प्रवर्तन्ते किञ्चित् वस्तु अस्ति न वा इति पृष्टे तदस्ति इत्यत्र किमपि प्रमाणमस्ति वा इति विचारः क्रियते प्रमाणमस्ति चेत् अस्ति प्रमाणं नास्ति चेत् नास्ति इति प्रमाणपरीक्षया निर्णयः क्रियते भवता तु वस्तु नास्ति इति प्रथमतः निश्चित्य अनन्तरं प्रमाणं न प्रवर्तते इति विपरीतं चिन्त्यते एतत् कथम् इति उपहासं क्रियते नायं साधुरध्यवसायः यतः प्रमाणप्रवृत्ति अप्रवृत्तिपूर्वकौ सम्भवासम्भवौ अवधार्येते वस्तुनः सम्भवासम्भवौ अवधार्येते न पुनः सम्भवासम्भवपूर्वके प्रमाणप्रवृत्ति अप्रवृत्ति किञ्चित् वस्तु न सम्भवति इति प्रथमतः युक्त्या निश्चित्य अनन्तरं तत्र प्रमाणं न प्रवर्तते इति निरूपयितुं शक्यते वा तथा न शक्यते एतत् अनेकथा चिन्तनप्रक्रिया इति उच्यते तत्र प्रथमतः तत्र युक्तिं विचार्य अनुभवः कथम् इति न पर्यालोच्यते युक्त्या वस्तुस्वरूपं पर्यालोच्य एतद् वस्तुस्वरूपं न भवति भवता तथा उच्यते वस्तुस्वरूपं प्रथमतः पर्यालोच्यते सन्तानिभ्यः सन्तानस्य भिन्नत्वेन वा अभिन्नत्वेन वा निरूपणं न शक्यते वस्तुस्वरूपं परीक्ष्यते युक्त्या केवलया युक्त्या वस्तुस्वरूपं परीक्ष्य तर्हि तव अनुभवः कथम् इत्युक्ते अत एव अनुभवः निरूपयितुं न शक्यते तस्मात् सन्निकर्षादिकं नास्ति एवं न वक्तव्यम् इति इदं सर्वं एकया रीत्या आपाततः कोटिरेव अग्रे गच्छति नायं साधुरध्यवसायः यतः प्रमाणप्रवृत्ति अप्रवृत्तिपूर्वकौ सम्भवासम्भवौ अवधार्येते न पुनः सम्भवासम्भवपूर्विके प्रमाणप्रवृत्ति अप्रवृत्ति यद्धि प्रत्यक्षादीनाम् अन्यतमेनापि प्रमाणेन उपलभ्यते तत् सम्भवति यत्तु न केनचिदपि प्रमाणेन उपलभ्यते तन्न सम्भवति इति व्याख्यानं स्वयमेव क्रियते इह तु यथास्वं सर्वैरेव प्रमाणैर्बाह्योऽर्थः उपलभ्यमानः कथं व्यतिरेकाव्यतिरेकादि विकल्पैर्न सम्भवति इत्युच्यते उच्येत उपलब्धेरेव ज्ञानव्यतिरेकेण नास्ति इति कथं भवता प्रथमतः निर्णीयते सर्वैरपि प्रमाणैः ज्ञानव्यतिरिक्तः पदार्थः उपलभ्यते अस्माकम् इति स्थिते तत्र पश्यन्तु उपलब्धिः प्रथमतः न परीक्षणीया इत्युक्ते युक्तिरपि कथं तर्हि परीक्ष्यते युक्तिरपि उपलब्धेरेव खलु साधनम् उपलब्धिः इति अन्ततो गत्वा अस्माकं पर्यवसानं तत्रैव यत्किमपि प्रमाणम् अस्माकम् उपलम्भमेव जनयति एवञ्च उपलब्धिं न परीक्ष्यते उपलब्धिर्न परीक्ष्यते मया युक्तिः परीक्ष्यते इति व्याहतं वचः युक्तिरपि तव किं करिष्यति एकाम् उपलब्धिं जनयति तस्मात् किं कर्तव्यम् उपलब्धिरेव परीक्षणीया तत्र किं चिन्त्यतां युक्त्या जायमानायाः उपलब्धेः इन्द्रियसन्निकर्षादिना जायमानायाश्च उपलब्धेः
मध्ये कस्य प्राबल्यं कस्य दौर्बल्यम् इति परीक्ष्यताम्। वयं तु कथं कुर्मः? अस्माकं तु दृष्ट्या श्रुत्या जायमाना काचन उपलब्धिरस्ति, एवमेव नेह नानास्ति किञ्चन इति श्रुतिर्वदति। तथा शाब्दबोधात्मिका काचन उपलब्धिरस्ति प्रपञ्चस्य विषये कः निर्णयः अस्माभिः स्वीकर्तव्यः इत्युक्ते श्रुतिः किञ्चित् वदति, अनुमानं किञ्चित् वदति, चक्षुरिन्द्रियसन्निकर्षः किञ्चित् बोधयति। सर्वाः अपि उपलब्धयः वर्तन्ते। उपलब्धीनां मध्ये प्रामाण्यपरीक्षा क्रियते। कृत्वा प्राबल्यदौर्बल्यादि चिन्तया एवं खलु तत्त्वनिर्णयाय यत्नः कर्तव्यः। सत्यं तथैव सर्वैरपि तथैव कर्तव्यम्। न च ज्ञानस्य विषयसारूप्यात् विषयनाशो भवति असति विषये विषयसारूप्यानुपपत्तेः इति। ज्ञानस्य विषयसारूप्यात् भवतां युक्तिरपि सम्यक् न इति। ज्ञानस्य विषयसारूप्यमस्ति इत्युक्तं। ज्ञानस्य विषयसारूप्यमस्ति भवतु, ज्ञानस्य विषयसारूप्यं भवतु, तथापि ज्ञाननाशे विषयनाशः इत्यत्र किं प्रमाणम् इति। ज्ञानं क्षणिकं, तत्सारूप्यात् सारूप्यं प्रतीयते तावदेव खलु। प्रतीतिं पश्यामश्चेत् ज्ञानं यदा अनुभूयते विषयस्वरूपं प्रतीयते इति। इदानीं प्रथमतः सोपानं विचारस्य। ज्ञानं यदा प्रतीयते विषयस्वरूपं प्रतीयते, समीचीनं, विषयाकारं प्रतीयते। इतः परं चिन्तनीयं, सः विषयः बहिर्विद्यते, तन्निष्ठविषयतानिरूपकत्वात् ज्ञानं विषयाकारं प्रतीयते वा, अथवा ज्ञानमेव तद्विषयात्मकं भवति वा इति तु पश्चात् चिन्तनीयं। तत्र झटित्येव भवता बहिर्विद्यमानविषयनिष्ठविषयतानिरूपकत्वात् ज्ञानस्य विषयाकारत्वं न इति निश्चित्य ज्ञानमेव विषयात्मकम् इति स्वीकृत्य ज्ञाननाशेन विषयनाशो भवति इति कल्पयितुं न शक्यते। न च ज्ञानस्य विषयसारूप्यात् विषयनाशो भवति। विषयसारूप्यं प्रतीयते तर्हि यतः ज्ञानात्मक एव विषयः इति वक्तव्यं चेत् ज्ञाननाशेन विषयनाशः इति कल्पनीयं प्रथमतः। ज्ञानमेव विषयो वा, तर्हि ज्ञानं नश्यति चेत् विषयोपि नश्येत् इति खलु बालोपि पृच्छति। किम् उच्यते भो, ज्ञानमेव विषयश्चेत् ज्ञानं तु झटिति नश्यति अग्रिमक्षणे, तर्हि विषयोपि नश्येत्। सत्यं तथैव इति कथम् अकस्मात् भवता निर्णयः स्वीक्रियते? असति विषये विषयसारूप्यानुपपत्तेः। यतोहि विषये पृथक् अविद्यमाने विषयसारूप्यस्यापि निरूपयितुम् अशक्यत्वात्। किमिदं ज्ञानस्य विषयसारूप्यम् इति वक्तव्यं। विषयसारूप्यं ज्ञाने अनुभूयते इत्युक्तं। किं तत् ज्ञानस्य विषयसारूप्यं? न एतत् विषयसारूप्यं निरूपयितुमेव विषयो नाम किञ्चित् पृथक् स्वीकर्तव्यः खलु। देवदत्तः यज्ञदत्तस्वरूपः इति वक्तव्यं चेत् यज्ञदत्तः इति कश्चिदस्ति, देवदत्तः इति अन्यः कश्चन अस्ति, तयोः समानाकारता। एककाले उपलभ्यमानत्वमेव विषयसारूप्यमिति न, तन्न एककाले उपलभ्यमानत्वं प्रमाणीकृतं तावदेव। एककाले उपलभ्यमानत्वमेव सारूप्यमिति न। सारूप्यं नाम तद्गतभूयो धर्मवत्वम् इत्येव। विषयः यथा अभिलप्यते तथैव ज्ञानमपि अभिलप्यते इति। विषयाभिलापः ज्ञानाभिलापश्च एकः इति कृत्वा नाम तदेव विषयाभिलापः इति पृथक् नोपलभ्यते, ज्ञानाभिलापः इति पृथक् नोपलभ्यते, ज्ञानमपि पृथक् नोपलभ्यते, विषयोपि एवं रीत्या युक्त्या कल्पितं तावदेव। अस्तु, न च ज्ञानस्य विषयसारूप्यात् विषयनाशो भवति असति विषये विषयसारूप्यानुपपत्तेः। विषये असति विषयसारूप्यस्यापि निर्वक्तुं शक्यत्वात्। सादृश्यं बहिरुपलब्धेश्च विषयस्य बहिरुपलब्धेः तत्र सारूप्यम् अपि सर्वथा भवता निरूपितं वा? न निरूपितम्। अहं पृच्छामि, ज्ञानम् अन्तः उपलभ्यते, विषयः बहिरुपलभ्यते, अनयोः सारूप्यमेव नास्ति। विषयस्तु स्थूलाकारेण उपलभ्यते, ज्ञानं तु अन्तः तथा नोपलभ्यते। विषयोपलब्धिः भिन्ना, ज्ञानोपलब्धिः भिन्ना इत्येव अनुभवः।
भवता अनुभवपरीक्षापि सम्यक् न कृता। यदि अनुभवपरीक्षा क्रियते तर्हि विषयज्ञानयोः उपलब्धिरपि भिन्ना, विषयस्तु बहिः उपलभ्यते। ज्ञानं कुत्र अस्ति इति प्राकृतजनानपि पृच्छतु, अन्तः वर्तते इति वदति। विषयः कुत्र अस्ति, बहिर्वर्तते इति वदति। विषयस्तु कीदृशः वर्तते, एवमेवं वर्तते, तस्य वर्णनं करोति। ज्ञानं कथं वर्तते इति पृष्टे ज्ञानम् अन्तः सूक्ष्मरूपेण अस्ति इति वदति। पश्चात् चिन्त्यतां, परन्तु सामान्यप्रतीतिः कीदृशी अस्ति, एवमेव खलु। किं जातं, ज्ञानस्य स्वरूपं वर्ण्यताम् इत्युच्यमाने अन्यत् किमपि वर्णयितुं न शक्यते इति कृत्वा ज्ञानं यद्विषयकं वर्तते तं विषयमादाय ज्ञानस्य स्वरूपं वर्ण्यते। एतद् दृष्ट्वा तव भ्रमो जातः, ज्ञानस्य विषयस्य च आकारः पृथक् नास्ति इति। तथा न। एतत्तु कुतः इत्युक्ते ज्ञानस्य आकारः उच्यताम् इति पृष्टे विषय एव अस्माभिः निर्दिश्यते इत्यस्य कारणं किम् इत्युक्ते ज्ञानस्य स्वतः कोऽपि आकारो नास्ति इति कृत्वैव। तत्र पात्रे विद्यमानस्य जलस्य कः आकारः इति पृष्टे पात्रस्य आकारः उच्यते खलु। पात्रमेव जलं वा? जलस्य कः आकारः इति पृष्टे तद्वत् जातमिदं। जलस्य कः आकारः इति पृष्टे विशिष्य किमपि निर्देष्टुं न शक्यते। यस्मिन् पात्रे स्थापितं तस्य पात्रस्य इति कृत्वा जलं पात्रं च एकम् इति भवति वा? न भवति। तत् पृथक् निर्देष्टुं न शक्यते। ज्ञानमित्येव निर्देष्टव्यं स्यात्। तस्मात् ज्ञाने यः विशेषः अवभासमानः सः विषयकृतः, विषयसम्बन्धकृतः इति कृत्वा ज्ञानस्य आकारे पृष्ठे विषयः निर्दिश्यते इति जातं। तद् दृष्ट्वा त्वया न भ्रमितव्यं, विषय एव ज्ञानम् इति। विषयकत्वात् तथा विषयकत्वमादाय एव तद् वक्तुं शक्यते। अन्यस्य वक्तुमशक्यत्वात् तथा लोके स्थितिर्जाता। तस्मात् ऐक्यम् आपादयितुम् इयं पर्याप्ता युक्तिर्न। असति विषये विषयसारूप्यानुपपत्तेः बहिरुपलब्धेश्च विषयस्य, अतः सारूप्यमपि नास्ति इति। अत एव साहोपलम्भनियमोऽपि प्रत्ययविषययोः उपायोपेयभावहेतुकः इत्यभ्युपगन्तव्यम्। इत्यस्ति वा? अत्र नास्ति। अस्तु, सम्यक्। अभेदवशात् सहोपलम्भः इत्यपि नास्ति। सहोपलम्भनियमः इति भवता उक्तं। तत् अन्यथा सिद्धं। कथम् अन्यथा सिद्धम् इत्युक्ते प्रत्यक्ष अनुभवस्थले विषयस्य ज्ञानसमकालत्वं वर्तते इति कृत्वा तथा कार्यकारणभावः सहभावेन कारणता वर्तते इति कृत्वा सहोपलम्भनियमो जातः। अतः अन्यथा सिद्धं तत् इति। अतः ऐक्यस्य गमकं न। अत एव सहोपलम्भनियमोऽपि प्रत्ययविषययोः भावहेतुकः। उपेयभावः कार्यकारणभावः वर्तते। विषयजन्यं ज्ञानमिति कृत्वा ज्ञानकाले विषयोऽपि उपलभ्यते इति अन्यथापि योजयितुं शक्यते इति। तत्र वस्तुगत्या भाटैः किं कृतम् एतस्य बौद्धस्य खण्डनाय अत एव तत्र कुमारिलभट्टैः ज्ञाततालिङ्गक अनुमानगम्यं ज्ञानम् इति व्यवस्थापितम् अस्य खण्डनाय। सः सिद्धान्तः आनीतः, बलात् आनीतः इति वत्। ज्ञाततालिङ्गकेन अनुमानेन ज्ञानम् उपलभ्यते। अस्य अर्थः कः? ज्ञानम् अनुमीयते। किमर्थं तथा उक्तं पश्यतु। घटस्य उपलब्धिकाले ज्ञानं नोपलभ्यते। सहोपलम्भनियम एव नास्ति भोः इति अस्य उपरि खण्डनाय। सहोपलम्भनियमो वा? सः उपलम्भ एव नास्ति। विषयः यदा उपलभ्यते तदा विषय एव उपलभ्यते, न तु ज्ञानं। ज्ञातता उपलभ्यते, ज्ञाततया विषयः उपलभ्यते, न तु ज्ञानं। विषयः उपलभ्यते, तत्र प्राकट्यम् उपलभ्यते, ज्ञातता उपलभ्यते, ज्ञाततया ज्ञानम् अनुमीयते। तर्हि विषयज्ञानं नास्ति। एवञ्च विषयज्ञानं विनैव विषयः प्रकटीभवति इति। विषयज्ञानं विनैव विषयः प्रकटीभवति इत्युक्ते कोऽर्थः इत्युक्ते ज्ञातदाश्रयो भवति इत्येव।
ज्ञाततां गृहीत्वा विषयज्ञानम् अनुमीयते इत्युक्तं। तथा च किं भवति विषयोपलम्भः ज्ञानोपलम्भः इति पृथगेव। प्रामाण्यवादे दीपिकायामपि आगतं। प्रामाण्यवादे स्वतःप्रामाण्यवादे एवं ज्ञानं यया सामग्र्या उपलभ्यते तया सामग्र्या ज्ञानप्रामाण्यं तदर्थम् इदम् आगतं खलु तत्रैव पठ्यते। सः सिद्धान्तः एतस्य खण्डनाय आनीतः इत्येव वक्तव्यं तथा सहोपलम्भनियमः इति न वक्तव्यम् इति। अपि च घटज्ञानं पटज्ञानम् इति विशेषणयोरेव घटपटयोर्भेदो न विशेष्यस्य ज्ञानस्य भेदो नास्ति। इदं सर्वं किमर्थम् उच्यते ज्ञानविषययोः सारूप्यम् इति त्वया यदुच्यते तत् सर्वथा भञ्जनीयं। ज्ञानविषययोः किमपि सारूप्यं नास्ति। ज्ञानम् एकं विषयः भिन्नः इति वदामि। कथं घटज्ञानं पटज्ञानम् इति विशेषणयोरेव घटपटयोर्भेदो न विशेष्यस्य ज्ञानस्य। मया एतत् कथम् उच्यते साक्ष्यात्मकम् एकविधं विज्ञानं स्वीक्रियते, वृत्त्यात्मकम् अन्यच्च विज्ञानं स्वीक्रियते। मदीयव्यवस्था अन्या भवति। न व्यवस्था कथं कर्तव्या इति पश्चात् चिन्तनीयं। प्रथमतः अनुभवः कीदृशः तत् परीक्ष्यताम्। घटज्ञानं पटज्ञानम् इति ज्ञानम् इति अनुवर्तते खलु। अनुवर्तमानम् एकं व्यावर्तमानं भिन्नम् इति उत्सर्गतः काचन युक्तिरस्ति। तां युक्तिं पश्यामश्चेत् कथं भवति घटज्ञानं पटज्ञानं गुड्यज्ञानं पुस्तकज्ञानम् एवं ज्ञानम् इति एकः कश्चन पदार्थः अनुवर्तमानः दृश्यते। एवं विशेषणानि भिद्यन्ते। घटज्ञानं पटज्ञानम् इति विशेषणयोरेव घटपटयोर् भेदः प्रतीयते न विशेष्यस्य ज्ञानस्य। यथा शुक्लो गौः कृष्णो गौः इति शौक्ल्यकार्ष्ण्ययोरेव भेदः न गोत्वस्य। सर्वानुगतं गोत्वम् एकं प्रतीयते। गोत्वम् एकम् इति अनुगततया कल्पयितुं शक्यं किञ्चित् अपेक्ष्य खलु अनुगतप्रतीतिर्भवति। तदवश्यं वक्तव्यं। घटज्ञानं पटज्ञानम् इत्यत्रापि ज्ञानम् इति किञ्चित् अनुवर्तते चेत् अवश्यम् अनुगतः कश्चन अंशः तत्र अस्ति इति निर्णेतव्यम् इत्येव। तत् ज्ञानत्वम् इत्युच्यताम्। साक्ष्यात्मकः कश्चन अन्यपदार्थः इत्युच्यताम्। किमपि उच्यताम्। यथा शुक्ला गौः कृष्णा गौः इत्यत्र गौः व्यक्तिः भिन्ना, गोत्वम् एकं, किञ्चित् अनुगतम् एकम् आदाय एव तद् व्यवस्थाप्यते सर्वैरपि। तदवगन्तव्यं। तद् जातिर्वा अन्यत् किञ्चित् पदार्थो वा तत्सर्वं प्रक्रियाभेदेन भिद्यते। यथा गौः शुक्लो गौः कृष्णो गौः इति शौक्ल्यकार्ष्ण्ययोरेव भेदः न गोत्वस्य। गोरपि भेदः अस्ति खलु इति पृच्छेत्। अस्तु गौरपि भिन्ना, गोत्वं भिन्नं नास्ति। अद्वैतसिद्धान्तेपि किं क्रियते वृत्तिरपि भिन्ना, साक्षी एकः। द्वाभ्यां च भेदः एकस्य सिद्धः भवति एकस्माच्च द्वयोः। द्वाभ्याम् एकस्य भेदः एकः द्वित्वेन निरूपणीयात् पदार्थात् एकत्वेन निरूपणीयः पदार्थः भिन्नः भवति। द्वाभ्याम् एकः भिन्नः, द्वाभ्याम् एको भिन्नः नाम द्वित्वेन निरूप्यमाणात् पदार्थात् एकत्वेन निरूप्यमाणः पदार्थः भिन्नो भवति। द्वाभ्यां च भेदः एकस्य सिद्धो भवति एकस्माच्च द्वयोः। तस्मात् अर्थज्ञानयोर्भेदः सारूप्यं नास्ति। अर्थस्तु भिन्नत्वेन निरूप्यमाणः, ज्ञानं तु एकत्वेन निरूप्यमाणः। निरूपणं च कथमिति पृष्टे कर्तव्यम्, आलोचनीयं। ज्ञानं नाम कः पदार्थः यः एकत्वेन अध्यवसातुं शक्यः इति पश्चात् विचार्यतां। परन्तु विचारक्रमः अयमेव इति। यथा घटदर्शनं पटस्मरणम् इत्यत्रापि प्रतिपत्तव्यं तथा। पश्यन्तु ज्ञानविषयेपि मया पक्षपातो न क्रियते, क्वचित् एवमपि दृश्यते। तथा घटदर्शनं घटस्मरणम् इति। घटदर्शनं घटस्मरणं तत्र किं जातम् अनुवर्तमानः भवति घटः, सः एकः। दर्शनं स्मरणम् इति भिन्नं, तत्र ज्ञानं भिन्नं, विषयः एकः। तदेव तत्र अनुवर्तमानस्य एकत्वेन निरूपणीयत्वं,
व्यावर्तमानस्य भिन्नत्वेन निरूपणीयत्वं क्वचित् विषयः एको भवति ज्ञानं भिन्नम् एकस्यैव घटस्य प्रत्यक्षज्ञानम् अनुमित्यात्मकं ज्ञानं स्मरणात्मकं ज्ञानं ज्ञानानि भिन्नानि विषयः एकः इत्यपि भवति यथा घटदर्शनं पटस्मरणम् इत्यत्रापि प्रतिपत्तव्यम् इत्युक्ते विशेष्यम् एकं विशेषणं भिन्नम् इत्यपि नियमो न व्यावर्तमानम् अनुवर्तमानम् इत्येव चिन्तनीयं कदाचित् विशेषणं व्यावर्तमानं स्यात् विशेष्यम् अनुवर्तमानं स्यात् विशेष्यं व्यावर्तमानं स्यात् विशेषणम् अनुवर्तमानं स्यात् द्वैधा दृश्यते लोके अत्रापि हि विशेष्ययोरेव दर्शनस्मरणयोर्भेदो न विशेषणस्य घटस्य घटस्मरणं घटदर्शनं विशेष्यं किं स्मरणं दर्शनं च विशेष्यं तद्भिन्नं विशेषणम् एकम् इत्युक्ते विशेषणविशेष्यभावकृतभेदो न अयम् इति विशेष्यं चेत् एकं विशेषणं चेत् भिन्नम् एवं न व्यवस्था यद् अनुवर्तमानं किं यत् व्यावर्तमानं तदेव द्रष्टव्यम् इति व्यवस्थां करोति नाम वास्तविकभेदः कुत्र कल्पनीयः औपाधिकभेदः कुत्र इति एतत् सर्वं परीक्षैव क्रियते ज्ञानम् इति पदार्थस्य भेदः वास्तविको न इति अद्वैतसिद्धान्ते व्यवस्था क्रियते इत्युक्ते एतदेव कारणं ज्ञानस्य आत्मस्वरूपस्य ज्ञानस्य औपाधिक एव भेदः औपाधिकभेदः कुत्र वक्तव्यः वास्तविकभेदः कुत्र वक्तव्यः इति चिन्तनीयं खलु यस्य भेदः कञ्चन उपाधिमादाय एव निरूपयितुं शक्यः न स्वरूपेण ग्रहीतुं शक्यः तस्य औपाधिको भेदः घटपटयोर्भेदः स्वाभाविकः न औपाधिकः कुतः घटत्वेन पटत्वेन च निरूपयितुं शक्यः ज्ञानयोर्भेदस्तु औपाधिकः न स्वाभाविकः कुतः ज्ञानत्वेन निरूपयितुं न शक्यः किन्तु घटविषयकज्ञानत्वेन पटविषयकज्ञानत्वेन च निरूपणीयः तर्हि घटविषयकत्वपटविषयकत्वरूप उपाधिकृतः अनयोर्भेदः तत् पश्चान्तरणीयतां साक्षी इत्यपि शब्दः मया नोच्यते इदानीं ज्ञानम् इत्येव यदा तर्हि एकत्वेन अध्यवसातव्यं भवति तत् निश्चीयते तर्हि तादृशं किञ्चित् कश्चित् ज्ञानपदार्थः अन्वेषणीयः स च अन्विष्यमाणः आत्मस्वरूप एव भवति इति अस्माभिरुच्यते तर्हि घटविषयकत्वेन पटविषयकत्वेन च व्यावर्तनीयः कः पदार्थः ज्ञानम् इत्युक्ते तद् वृत्त्यात्मकम् इत्युच्यताम् इदं च स्थिरं साक्ष्यात्मकं तस्य तत्तद्विषयसन्निकर्षेण जन्यत्वं वक्तुं न शक्यते तर्हि जन्यत्वं कस्य वक्तव्यं वृत्त्यात्मकस्य उच्यताम् इति वृत्त्यात्मकं साक्ष्यात्मकम् इति द्वैविध्यं ज्ञानस्य स्वीकृत्य व्यवस्थां करिष्यामः अनुभवोपि सङ्गच्छते इदं सर्वं सङ्गच्छते निरूपयितुं शक्यते श्रुतिरपि अनुकूला वर्तते तस्मात् व्यवस्थाकरणाय एते सर्वे पदार्थाः अपेक्ष्यन्ते अकस्मात् किमपि न वक्तुं शक्यते इत्येव यथा क्षीरगन्धः क्षीररसः इति विशेष्ययोरेव गन्धरसयोर्भेदः न विशेषणस्य क्षीरस्य तद्वत् क्षीरगन्धः क्षीररसः इत्यत्र किं जातं क्षीरं तदेव तस्य गन्धः रसः इति भिन्नं न विशेषणस्य क्षीरस्य इति तद्वत् अपि च द्वयोर्विज्ञानयोः पश्यन्तु अनेन किं जातम् इदानीं किं निर्णीतम् इत्युक्ते सारूप्यं नास्ति इति सारूप्यं नास्ति ज्ञानम् एकरूपेण अनुभूयते विषयस्तु अनेकत्वेन निरूपणीयः भवति ज्ञानम् एकत्वेन निरूपणीयः भवति तर्हि एकत्वेन निरूपणीयात् ज्ञानात् अनेकत्वेन निरूपणीयस्य च विषयस्य किं सारूप्यं वर्तते इति अपि च द्वयोर्विज्ञानयोः पूर्वोत्तरकालयोः स्वसंवेदनेनैव उपक्षीणयोः इतरेतरग्राह्यग्राहकत्वानुपपत्तिः ततश्च विज्ञानभेदप्रतिज्ञा क्षणिकत्वादिधर्मप्रतिज्ञा स्वलक्षण सामान्यलक्षण वास्यवासकत्व अविद्योपप्लव सधर्मत्व सधर्म अविद्योपप्लव सधर्म बन्धमोक्षादि अस्तु अविद्योपप्लव सदसद्धर्म बन्धमोक्षादि प्रतिज्ञाश्च स्वशास्त्रगताः ताः हीयेर् पुनः पठामि अपि च द्वयोर्विज्ञानयोः पूर्वोत्तरकालयोः स्वसंवेदनेनैव उपक्षीणयोः
स्वसंवेदनेनैव उपक्षीणयोः अर्थम् उक्त्वा गच्छामः अग्रे द्वयोर्विज्ञानयोः इदानीं विज्ञानद्वयं स्वीक्रियतां घटज्ञानं पटज्ञानमिति द्वयोर्विज्ञानयोः पूर्वोत्तरकालयोः घटज्ञानकाले पटज्ञानं नास्ति तव रीत्या सर्वं ज्ञानं क्षणिकं घटज्ञानकाले पटज्ञानं नास्ति तर्हि द्वयोर्विज्ञानयोः पूर्वोत्तरकालयोः स्वसंवेदनेनैव उपक्षीणयोः एकैकमपि ज्ञानं स्वसंवेदनं स्वमात्रविषयकं घटज्ञानस्य कः विषयः घटज्ञानमेव विषयः घटज्ञानमेव घटः इति कृत्वा घटोपि विषयः इति उच्यते त्वया घटज्ञानमेव घटः इति कृत्वा घटोपि विषयः इति उच्यते वस्तुगत्या घटज्ञानमेव विषयः पटज्ञानस्य पटज्ञानमेव विषयः एवञ्च स्वमात्रविषयकतया उपक्षीणयोः नष्टयोः घटज्ञानं विषयीकृत्य नष्टं पटज्ञानं विषयीकृत्य नष्टम् इति तव मतं तर्हि द्वयोर्विज्ञानयोः पूर्वोत्तरकालयोः स्वसंवेदनेनैव उपक्षीणयोः अर्थः जातः उपक्षीणयोः इतरेतरग्राह्यग्राहकत्वानुपपत्तिः इतरेतरग्रहणं न सम्भवति एकं ज्ञानम् अन्यस्य ज्ञानस्य ग्राहकं न भवति किन्तु स्वयमेव स्वस्य ग्राहकम् इति त्वया वक्तव्यं खलु ग्राह्यग्राहकभावो नास्ति एकं ज्ञानम् अन्यस्य ज्ञानस्य ग्राहकम् इति नास्ति ग्राह्यग्राहकत्वानुपपत्तिः ततश्च अस्तु तेन किम् इत्युक्ते ततश्च विज्ञानभेदप्रतिज्ञा क्षणिकत्वादिधर्मप्रतिज्ञा अनेकाः तव प्रतिज्ञाः तव शास्त्रे विद्यमानाः सिद्धान्ताः अनेके सिद्धान्ताः न सम्भवन्ति इति कुतः एकैकं पश्यामः विज्ञानभेदप्रतिज्ञा न सम्भवति विज्ञानं परस्परं भिन्नम् इति वक्तव्यं खलु विज्ञानं घटज्ञानं पटज्ञानं च भिन्नं क्षणिकं भिन्नम् इति ग्राह्यं भिन्नत्वग्रहः कथं भवति उच्यताम् अनियोगिप्रतियोगिग्रहपूर्वकः खलु भिन्नत्वग्रहः अनियोगी कः घटज्ञानं पटज्ञानम् अनियोगी प्रतियोगी इति किमपि वक्तव्यं तर्हि अनियोगिप्रतियोगिनोः युगपत् ग्रहं विना भेदग्रहः कथं भवति युगपत् युगपत् नापेक्षते वा युगपत् स्थितिरपेक्षते खलु घटस्मरणं न ज्ञानं ययोर्भेदो गृह्यते घटज्ञानपटज्ञानयोः तर्हि घटज्ञानमपि मम अस्ति पटज्ञानमपि मम अस्ति तच्च घटज्ञानं पटज्ञानात् भिन्नमिति वक्तव्यं खलु भेदग्रहकाले नास्ति वा प्रतियोगिज्ञानम् अस्ति न इदानीमपि अस्ति भेदग्रहकाले अस्ति भेदग्रहकाले प्रतियोगिज्ञानम् अपेक्षते अनियोगिज्ञानम् अपेक्षते भेदग्रहकाले नास्ति वा अनुभवं पश्यतु इदम् अस्मात् भिन्नम् इति यदा प्रतीयते इदमपि भवता प्रतीयते इदमपि प्रतीयते भेदोपि प्रतीयते इदानीं भेदग्रहकाले न प्रतीयते वा चक्षुः उद्घाट्य पश्यतु भेदग्रहकाले अस्य पीठस्य अस्य यन्त्रस्य च भेदप्रतीतिकाले इदमपि प्रतीयते तदपि प्रतीयते अनयोर्भेदोपि प्रतीयते इति वक्तव्यं तर्हि ज्ञानयोर्यदा भेदः प्रतीयते तर्हि ज्ञानज्ञानं द्वयोर्ज्ञानयोर्ज्ञानं भेदेन सह गृह्यते इति वक्तव्यं तद् ज्ञानज्ञानं कस्य द्वयोर्ज्ञानं कस्य इति वक्तव्यम् अत्र यत्नप्रभायां किमपि अस्ति वा पश्यामि बौद्धेन न शक्यते तदेव तथा च तयोर्भेदप्रतिज्ञा न युक्ता क्रमिकयोः स्वप्रकाशयोः क्षणिकज्ञानयोर्मिथो ग्राह्यग्राहकत्वम् अयुक्तं नाम एकं ज्ञानम् अन्यत् ज्ञानं न गृह्णाति तस्मात् स्वस्मात् सः भिन्नो वा न वा इति कथं जानाति अहं भवन्तं गृह्णामि चेदेव खलु भवत्सकाशात् अहम् अन्यः इति मया ज्ञातुं शक्यते अन्ततो गत्वा तावद्वा चिन्त्यतां तावदेव पर्याप्तम् इति भाति भवदपेक्षया अहम् अन्यः इति मया ज्ञातव्यं चेत् भवन्तं गृहीत्वा खलु ज्ञातुं शक्यते भवन्तम् अहं अवगच्छामि तर्हि अहम् अन्यः इति मया अवगम्यते इति एकं ज्ञानम् अन्यत् ज्ञानम् अवगच्छति वा न अवगच्छति तर्हि स्वस्मिन् अन्यापेक्षया भेदः तेन कथं गृह्यते
इति ज्ञानयोर्द्वयोर्भेदग्रहः न भवति इति एका युक्तिः। तयोर्भेदप्रतिज्ञा न युक्ता धर्मिप्रतियोगिनोर्मिधः परेण च अग्रहेण। मिथः न गृह्यते, परेणापि न गृह्यते। परेणापि न गृह्यते इति मया पूर्वमुक्तं, मिथोपि न गृह्यते। परेण च अग्रहेण भेदग्रहायोगात् तथा च तयोर्भेदग्राहकसामग्र्यभावात् तत्र भेदग्राहक किं भेदग्राहक किमपि गतम् अत्र ग्रन्थे। अस्तु, ग्राहकसामग्री नास्ति इति कृत्वा भेदग्रहो न भवति। तस्मात् ज्ञानद्वयं भिन्नम् इति प्रतिज्ञा तव भग्ना भवति। अनन्तरं तुल्यरीत्या सर्वं योजनीयं। क्षणिकत्वादिधर्मप्रतिज्ञा, सर्वं क्षणिकम् इति प्रतिज्ञा वर्तते। एतत् कथम्? एवं पक्षसाध्यहेतुदृष्टान्तयोर्भेदाभावे इदं क्षणिकम् असत् इति प्रतिज्ञा न युक्ता। सर्वतो व्यावृत्तं व्यक्तिमात्रत्वं स्वलक्षणम् अनेकानुगतं सामान्यम् अतद्व्यावृत्तिरूपम् इति प्रतिज्ञा च न युक्ता। अग्रे क्षणिकत्वादिधर्मप्रतिज्ञा स्वलक्षणं सामान्यलक्षणम् इति द्वयमस्ति। स्वलक्षणम् इत्यस्य कोऽर्थः? व्यक्तिमात्रत्वं स्वलक्षणत्वं, तद्व्यक्तिः स्वलक्षणम् इत्यर्थः। सामान्यं नाम किं? नैयायिकैः अनुगतः कश्चन भावधर्मः उच्यते, तत्स्थाने बौद्धैः किमुच्यते? अपोहवादः इति। अतद्व्यावृत्तिः अपोहः इत्युच्यते। सामान्यमिति भावपदार्थः कश्चित् नाङ्गीक्रियते, तर्हि अनुगतव्यवहारः कथम् इति पृष्टे तदन्यभिन्नत्वम् अयमेव अपोहः इत्युच्यते। अपोहो नाम तदन्यापोहः इत्यर्थः। अपोहशब्दस्य व्यावृत्तिः इत्येव अर्थः। तदन्यभिन्नत्वं सर्वत्र अस्ति खलु। घटेषु घटः सर्वेषु घटेषु अनुगतधर्मः कः इति पृष्टे घटत्वम् इति परे वदन्ति। घटत्वम् इति परे वदन्ति। बौद्धास्तु यथाशक्ति भावपदार्थं निराकर्तुम् इच्छन्ति। यथाशक्ति कश्चित् भावपदार्थो नाङ्गीकर्तव्यः इति। तर्हि किं कर्तव्यं? सर्वेषु घटेषु अनुगतं किं वर्तते इत्युक्ते घटभिन्नभिन्नत्वं सर्वेषु घटेषु अस्ति इति। एतत् नैयायिकाः झटिति खण्डयन्ति। कथम् इत्युक्ते, भोः घटभिन्नभिन्नत्वम् इति त्वया उक्तं, घटभिन्नभिन्नत्वं सर्वेषु घटेषु वर्तते इति त्वया व्यवस्थापनीयं। घटभिन्नभिन्नत्वं नाम कोऽर्थः? घटत्वावच्छिन्नप्रतियोगितागभेदवत् भिन्नत्वम् इत्यर्थः। न तु तद्व्यक्तित्वावच्छिन्नप्रतियोगितागभेदवत् तद्व्यक्तित्वावच्छिन्नप्रतियोगितागभेदः व्यक्त्यन्तरे भवति, तर्हि तद्भिन्नत्वं वक्तुं न शक्यते। तर्हि घटभिन्नभिन्नत्वं सर्वेषु घटेषु वर्तते इति वक्तव्यं चेत् घटत्वावच्छिन्नप्रतियोगितागभेदवत् भिन्नत्वं वक्तव्यं। तर्हि भेदः घटत्वावच्छिन्नप्रतियोगितागभेदः वक्तव्यः। तत्र प्रतियोगितावच्छिन्नं घटत्वं किं? प्रतियोगितावच्छेदकतया वक्तव्यं घटत्वं किं? तत् जातिरूपं वा? तर्हि जातिस्वीकृता एव इति। एवञ्च अभावरूपम् इति निरूपयितुं न शक्यते। सामान्यपदार्थः अभावरूपः इति अवश्यं न वक्तव्यम् इति। अस्तु, एवं सामान्यलक्षणम् इति किञ्चिदस्ति। सामान्यलक्षणं नाम पदार्थः, लक्षणशब्देन स्वलक्षणं, सामान्यलक्षणं लक्षणशब्देन पदार्थः उच्यते। स्वम् इति व्यक्तिः, सामान्यम् इति अपोहः, जातिस्थानीयः। एतत् त्वया निरूपणीयं खलु। प्रथमतः स्वलक्षणं निरूप्य अनन्तरं सामान्यलक्षणं निरूपणीयं चेत् सामान्यपदार्थस्य अपोहरूपस्य अपि कल्पने किं प्रमाणम्? अनुगतप्रतीतिः इति। अनुगतप्रतीतिः त्वया निरूपयितुं न शक्यते, सर्वस्यापि ज्ञानस्य स्वमात्रग्राहित्वात् इति। एवं वास्यवासकत्वं नाम कोऽर्थः? अत्र रत्नप्रभायामस्ति। उत्तरकालीनज्ञानं वास्यम् उत्तरलीनज्ञानम् इत्यस्ति। अत्र उत्तरकालीनम् इति स्यात्। पूर्वकालीनज्ञानं वासकम्,
उत्तरनीलज्ञानम् इत्यस्ति वा उत्तरनीलज्ञानम् उत्तरकालीनं भवतु उत्तरकालीनं वा उत्तरज्ञानम् इति तात्पर्यं भवतु उत्तरकालीनं ज्ञानं वास्यं वास्यं नाम वासनाजन्यं वासना इति पूर्वज्ञानम् उच्यते पूर्वज्ञानजन्यम् उत्तरज्ञानं पूर्वपूर्वज्ञानजन्यम् उत्तरज्ञानमिति पूर्वपूर्वज्ञानम् एव उत्तरज्ञानस्य जनकं तत्र जन्यजनकभावः इत्येव विवक्षा वास्यं वासकम् इति किञ्चित् तेषां पारिभाषिकम् इति अस्ति तत्र उत्तरज्ञानस्य पूर्वज्ञानं जनकम् इति भवता व्यवस्था कर्तव्या उत्तरज्ञानं पूर्वज्ञानं च ज्ञानद्वयम् एकेन प्रथमतः अवगन्तव्यं खलु एकः अवगन्तः नास्ति उत्तरज्ञानपूर्वज्ञानयोः एकः अवगन्तः अस्ति वा न वा नास्ति सोऽपि क्षणिकः तर्हि द्वयोर्मिलित्वा अवगन्तः स्थिरः कोऽपि नास्ति पदार्थो नास्ति चेत् इदमपि वक्तुं न शक्यते विद्योपप्लव अनन्तरं विद्योपप्लवः वा अविद्योपप्लवः विद्योपप्लवः न अविद्योपप्लवः अविद्यासंसर्गः तेन नीलम् इति सद्धर्मः अविद्योपप्लववशात् नीलम् इति सद्धर्मः सतो धर्मः नरविषाणम् इति असद्धर्मः ओ तथा एवम् अविद्योपप्लवसदसद्धर्म इति अस्ति खलु अविद्यासंसर्गेण सद्धर्मः तदभावाद् असद्धर्मः अविद्यासम्बन्धेन नीलम् इति सद्धर्मः नरविषाणम् इति असद्धर्मः अमूर्तम् इति सदसद्धर्मः किमपि भवतु भो एतत् सर्वम् इदानीं पठित्वा प्रयोजनमेव नास्ति एवं बन्धमोक्षप्रतिज्ञा च सर्वत्र युक्तिः समाना किमपि भवतु एतादृशपदार्थकल्पनं सर्वं यत्किमपि क्रियतां सर्वम् अनुगतं किञ्चित् प्रत्ययं स्वीकृत्य एव तदेव न स्वीक्रियते चेत् स्वशास्त्रे विद्यमानाः इमाः सर्वापि प्रतिज्ञाः हि एरन् इति किञ्चान्यत् विज्ञानमित्यभ्युपगच्छता बाह्योऽर्थः स्तम्भकुड्यम् इत्येवं जातीयः कः कस्मान्नाभ्युपगम्यते इति वक्तव्यं विज्ञानम् इति प्रतीतिमादाय विज्ञानम् अभ्युपगच्छति खलु भवान् स्तम्भः कुड्यम् इत्यपि अनुभूयते बाह्यपदार्थाः ते मया न स्वीक्रियन्ते विज्ञानम् इति तु अनुभवबलात् स्वीक्रियते तर्हि अभ्युपगच्छता बाह्योऽर्थः कुड्यम् इत्येवं जातीयकः कस्मान्नाभ्युपगम्यते इति वक्तव्यं विज्ञानम् अनुभूयते इति चेत् विज्ञानम् अनुभूयते अतएव अभ्युपगम्यते इत्युक्ते बाह्योऽर्थोऽपि अनुभूयते एव इति युक्तम् अभ्युपगन्तुम् अनुभवबलात् चेत् उभयमपि अनुभूयते इत्येव तुल्यम् अथ विज्ञानं प्रकाशात्मकत्वात् प्रदीपवत् स्वयमेव अनुभूयते न तथा बाह्योऽर्थः इति चेत् विज्ञानं विज्ञानस्वरूपमिति कृत्वैव तस्य अनुभवाय अन्यस्य अपेक्षा नास्ति स्वयमेव अनुभूयते बाह्योऽर्थस्तु अनुभूयते परन्तु विज्ञानात्मकं नास्ति इति कृत्वा विज्ञानबलाद् अनुभूयते तर्हि विज्ञानमेव बाह्योऽर्थः इति कल्पनया व्यवस्था कर्तुं शक्यते चेत् लाघवं भवति इति इदमेव खलु उक्तम् अनुभूयते इति सत्यं परन्तु विज्ञानं स्वयमेव अनुभूयते विषयस्तु विज्ञानबलाद् अनुभूयते इदमेव वैलक्षण्यम् अथ विज्ञानं प्रकाशात्मकत्वात् प्रदीपवत् स्वयमेव अनुभूयते न तथा बाह्योऽर्थ इति चेत् अत्यन्तविरुद्धां स्वात्मनि क्रियाम् अभ्युपगच्छसि अग्निरात्मानं दहति इति वत् तर्हि विज्ञानं स्वयमेव अनुभूयते इत्यस्य कोऽर्थः स्वविषयकं भवति इति तर्हि क्लेश एव यतः विज्ञानं कर्मकर्तृविरोधः स्वविषयकत्वं स्वीकृतं त्वया विज्ञानं स्वमेव विषयीकरोति इत्युक्ते तदेव अयुक्तं तया अयुक्त्या किं जातं स्वयमेव स्वात्मानं विषयीकुर्वत इदं विज्ञानमपि दुर्निरूपं जातं केनचित् कयाचित् रीत्या दुर्निरूपताम् उक्त्वा खलु बाह्योऽर्थः त्वया अपलपनीयः न अनुभूयते इति न वक्तुं शक्यते अनुभूयते तथापि दुर्निरूपत्वात् उपेक्ष्यते इति वक्तव्यं तर्हि ज्ञानमपि इदं दुर्निरूपमेव जातं कुतः स्वमेव प्रकाशयति इत्युच्यमाने लोकमर्यादां नानुसरति अग्निस्तु स्वात्मानमेव दहति इति न दृश्यते कर्मकर्तृविरोधं स्वीकृत्य
यदि उच्यते तर्हि विज्ञानमपि अनुभूयमानं विज्ञानमपि त्वया अपलपनीयमेव अनुभूयमानं विज्ञानम् अपलपनीयमेव इति जातं स्वात्मनि क्रियाम् अभ्युपगच्छद्भिः अग्निरात्मानं दहति इति वद अविरुद्धं तु लोकप्रसिद्धं स्वात्मं व्यतिरिक्तेन विज्ञानेन बाह्योऽर्थः अनुभूयते इति नेच्छसि अहो पाण्डित्यं महद्दर्शितं तव पाण्डित्यं सम्यक् प्रकाशितमस्ति इति उपहासः कुतः उपहासः स्वात्मं व्यतिरिक्तेन विज्ञानेन बाह्योऽर्थो अनुभूयते इति लोकमर्यादा स्वात्मव्यतिरिक्तेन नाम स्वव्यतिरिक्तेन इति स्वं विषयः कथम् अनुभूयते स्वव्यतिरिक्तेन विज्ञानेन तर्हि विज्ञानमपि उत्पद्यमानं विषयविषयकम् उत्पद्यमानं विज्ञानमपि स्वव्यतिरिक्तेन अन्येन अनुभूयते इति वक्तव्यं लोकरीतिम् अनुसरता लोकरीतिं यदि न अनुसरति तर्हि अनिर्वचनीयता आगता ताम् अनिर्वचनीयताम् उक्त्वा एव विषयस्य दुर्निरूपता उच्यते तर्हि ज्ञाने अपि इयम् अनिर्वचनीयता आगता यतोहि लोकरीतिः कथमस्ति स्वव्यतिरिक्तेन विज्ञानेन घटः अनुभूयते तर्हि विज्ञानस्यापि स्वव्यतिरिक्तेन अन्येन अनुभूयमानत्वं वक्तव्यं लोकरीतिम् अनुसरता नैयायिकस्तु कथं करोति तथैव करोति विज्ञानं विज्ञानान्तरेण स्वव्यतिरिक्तेन अनुव्यवसायात्मकेन अवगम्यते इत्येव अनुसरति तथैव अनुसर्तव्यं लोकरीतिः सा एव अस्ति नैयायिकः खलु मध्यस्थः अस्यां चर्चायां नैयायिकः मध्यस्थः न च अर्थव्यतिरिक्तमपि विज्ञानं स्वयमेव अनुभूयते स्वात्मनि क्रियाविरोधादेव अर्थव्यतिरिक्तमपि विज्ञानं स्वयमेव अनुभूयते वा तत्र भवता किमुक्तं विज्ञानं स्वयमेव अनुभूयते अर्थस्तु विज्ञानबलाद् अनुभूयते इत्युक्तं कोऽर्थः किञ्चित् परीक्ष्यतां विज्ञानं स्वयमेव अनुभूयते इत्युक्ते अर्थसम्बन्धं विना इति वक्तुं शक्यते वा न अर्थसम्बन्धं विना किमपि विज्ञानं कदापि केनापि न अनुभूतं तस्मात् विज्ञानं स्वयमेव अनुभूयते इति प्रतिज्ञा अपि असङ्गता अर्थस्तु विज्ञानेन सह अनुभूयते विज्ञानम् अर्थेन सह अनुभूयते तर्हि को विशेषः इति न च अर्थव्यतिरिक्तमपि विज्ञानम् अर्थव्यतिरिक्तं भवतु परन्तु स्वयमेव अनुभूयते वा अर्थसम्बन्धं विना न अनुभूयते स्वात्मनि क्रियाविरोधादेव स्वयमेव अर्थसम्बन्धं विना अनुभूयते इत्युक्ते पुनः कर्मकर्तृविरोधः स्वात्मनि क्रियाविरोधो भवति इदं सूत्रं वा समापयितुं शक्यते वा इति यत्न क्रियमाणः अस्ति न शक्यते इति भाति यतः इतः परं पश्यामि ननु विज्ञानस्य स्वरूपव्यतिरिक्तग्राह्यत्वे किमस्ति इति पश्यामि कथम् अग्रे गच्छति ननु विज्ञानस्य स्वरूपव्यतिरिक्तग्राह्यत्वे तदप्यन्येन ग्राह्यं तदप्यन्येन इति अनवस्था प्राप्नोति नैयायिकं प्रति खण्डनं बौद्धः पृच्छति विज्ञानमपि विज्ञानान्तरेण अनुभूयते इति नैयायिकोक्तरीत्या स्वीक्रियते चेत् सर्वं सम्यक् भवति वा भवता वक्तव्यम् इदानीं मया उक्तं खलु नैयायिक एव मध्यस्थः तस्य सौहृदं स्वीकृत्य भवता किमुक्तम् इदानीं विज्ञानमपि विज्ञानान्तरेण अनुभूयते इति भवदीयसिद्धान्तः तथा अस्ति वा नैयायिकसिद्धान्तं भवानपि खण्डयति कुतः अनवस्थाम् उक्त्वा विज्ञानं विज्ञानान्तरेण अनुभूयते इत्युक्ते विज्ञानस्य परिभाषायां वृत्तेः स्वविषयकत्वम् इत्युक्तं वृत्तेः तदपि ग्रन्थान्तरे न स्वीकृतं वृत्तेः स्वविषयकत्वं नापेक्षते इति उक्तम् अस्तु स्वविषयकत्वस्वीकारेपि अद्वैतिनां रीतिः किञ्चित् भिन्ना अद्वैतिनां तु किं भवति वृत्त्यात्मकस्य ज्ञानस्य दुर्निरूपत्वम् इष्टं दुर्निरूपत्वं स्वीकृत्य स्वविषयकत्वम् इत्यादि कल्पने मम क्लेशो नास्ति शास्त्रस्य न्यायः सम्यक् आलोचनीयः कदाचित् परमतस्य निराकरणकाले स्वमतं न पर्यालोच्यते तथा न अयं तु विज्ञानवादी कथम् उपस्थितो वर्तते दुर्निरूपताम् उक्त्वा बाह्यं पदार्थं सर्वं खण्डयित्वा विज्ञानस्य पारमार्थिकत्वं
सम्यक् अवस्थापयितुम् इच्छति तत् कथं तत्रैव खण्डनं कर्तव्यं किमपि उच्यतां दुर्निरूपत्वं वक्तुम् उच्यते वा तर्हि स्वविषयकत्वम् उच्यतां विरोधो नास्ति दुर्निरूपत्वं स्वीकृतं चेत् स्वविषयकत्वादिकं भूषणमेव न तु दूषणं भवति इष्टापत्तिः इति वदेत् परिभाषाकारः पृष्टश्चेत् वृत्तौ स्वविषयकत्वं कथं कथं भवता कल्पितं मिथ्यैव खलु भवतु क्वचित् इष्यते मिथ्यात्वम् अनङ्गीकृत्य यदि स्वविषयकत्वादिकं लोकदृष्टविरोधं स्वीकृत्य कल्प्यते तर्हि महान् दोषः सः विज्ञानवादी बाह्यार्थं कथं खण्डितवान् दुर्निरूपत्वम् उक्त्वा इदानीं विज्ञानस्य विषये का कथा स्वविषयकत्वम् इति तद् दुर्निरूपं नास्ति वा तद् दुर्निरूपमेव तर्हि तदपि परित्यज्य शून्यवादं स्वीकुरु कुतः तव धैर्यं नास्ति शून्यवादं स्वीकुरु इति ननु विज्ञानस्य तर्हि इदानीं सः पृच्छति नैयायिकस्य सौहृदं स्वीकृत्य विज्ञानं विज्ञानान्तरेण गम्यते इत्युच्यते चेत् अनवस्था न भवति वा तस्मात् अनवस्थापरिहाराय स्वस्य स्वविषयकत्वं वक्तव्यम् इति अनवस्थापेक्षया स्वस्य स्वविषयकत्वं लघीयान् दोषः एतत् सम्यगेव सः न्यायः समीचीनः परिभाषायां तथैव खलु स्वीकृतं वृत्तेः स्वविषयकत्वं कुतः अनवस्थाभयात् इति अनवस्थाभयात् स्वविषयकत्वम् इति वदतः कः अभिप्रायः स्वविषयकत्वं दोषो न इति न परन्तु अनवस्थापेक्षया लघीयान् दोषः इति शास्त्रमर्यादा वर्तते समीचीना सा मर्यादा तां स्वीकृत्य खलु अहं वदामि इति बौद्धः न तु विज्ञानस्य किं वदति ननु विज्ञानस्य स्वव्यतिरिक्तग्राह्यत्वे स्वव्यतिरिक्तविज्ञानान्तरविषयकत्वे स्वीक्रियमाणे तदप्यन्येन ग्राह्यं तदप्यन्येन इत्यनवस्था प्राप्नोति तदेव स्वविषयकत्वं सम्यगेव स्वीकृतं भो न स्वविषयकत्वमित्येव स्वविषयकत्वमेव स्वीकृतं परिभाषायां सन्देहो मास्तु तथैव अगत्या कल्प्यते इत्युक्तम् अगत्या कल्प्यते इत्येव उक्तं तदपि अन्यैः अद्वैतभिः न स्वीकृतम् अन्येषु ग्रन्थेषु न स्वीकृतम् इदं तु किञ्चित् बालव्युत्पादनाय किञ्चित् सौकर्यमस्ति खलु तथा अवगमने अतः तथा उक्तं तावदेव अस्तु तथा तत्र अत्यन्तं विरुद्धं न इदानीं बौद्धेन तथा वक्तुं शक्यते वा इति तदुच्यते तद् विचार्यते अनवस्था प्राप्नोति अपि च प्रतीपवद अवभासकत्वात् ज्ञानस्य ज्ञानान्तरं कल्पयतः समत्वात् अवभासस्य अवभासकत्वानुपपत्तेः कल्पनानर्थक्यम् इति तत्र कल्पना अनर्थक्यमपि भवति प्रदीपस्य प्रकाशाय प्रदीपान्तरम् अपेक्षते वा नापेक्षते तद्वदेव ज्ञानस्य प्रकाशाय ज्ञानान्तरं नापेक्षते इति कल्पितां सम्यक् इति प्रतीयते खलु सम्यगेव ज्ञानस्य प्रकाशनाय ज्ञानान्तरं नापेक्षते विषयस्य तु जडत्वात् तत्प्रकाशनाय ज्ञानम् अपेक्षते अद्वैती भाषते इत्येव प्रतीयते खलु अद्वैती भाषते अतः विवेकः आवश्यकः अस्माकं कस्य मतं कीदृशमस्ति भाषणं समानं स्यात् परन्तु मनसि अन्यदस्ति अभिप्रायः विशिष्टाद्वैत भाष्यं पश्यतु भवान् समन्वयाधिकरणे भाष्यं पश्यामश्चेत् बहुत्र अद्वैतिनां यत् भाषणं तद्वदेव तत्रापि दृश्यते श्रीकण्ठभाष्यं पश्यतु तत्रापि तथैव निर्णयः परमात्मा प्रत्येतव्यः परन्तु एकस्य मनसि वर्तते परमशिवः परमात्मा इति अन्यस्य वर्तते श्रीमन्नारायणः परमात्मा इति एतत् सर्वं मनसि अन्यद् भवति शब्दस्तु एकः भवति अस्तु अत्र समयः जातः अद्य श्वः पश्यामः अग्रे